अद्य फेब्रुवरी मासस्य षोडश दिनांकः एव अहम् वडोदरा नगर्यां अल्कापुरी इति स्थाने अस्मि। अल्कापुरी वडोदरा नगरस्य बहु प्रसिद्ध स्थानमेव। अत्र गी गुड इति एका भोजनशाला अस्ति। गी गुड अद्य फेब्रुवरी मासस्य षोडश दिनांकः एव त्रयोविंशत्यधिकद्विसहस्रतमे वर्षस्य फेब्रुवरी मासस्य षोडश दिनांकः। गी गुड इति प्रसिद्ध भोजनशाला एव। अत्र गुजराती थाली भोजनं मिलति। अनन्तरं अत्र कत्यावाडी इति भोजनमपि अत्र मिलति। गी गुड इति भोजनमेव बहु सम्यक् स्थानमेव। पश्यतु कियत् सुन्दररीत्या भोजनशाला अस्ति इति। एतानि सर्वाणि मम मित्राणि एव। तैः सह अहम् आगतवान्। पञ्चजनाः सन्ति। एतत् भोजनशालायाः विशेषताम् अहं वदामि। प्रथमम् अहम् अत्र यदि यद् अस्ति तस्य चलनचित्रं स्वीकरिष्यामि। पश्यतु कियत् सुन्दरमिति। बहूनि खाद्य बहवः खाद्यपदार्थाः सन्ति। सुन्दररीत्या अत्र अलङ्कारं कृत्वा अत्र स्थापनं कृतवन्तः। बहवः पदार्थाः सन्ति। पश्यतु केवलं पञ्च सार्धत्रिशतं रूप्यकाणि एव बुफे रीत्या। यावत् इच्छति तावत् खादितुं शक्यते। बहवः पदार्थाः सन्ति। पश्यतु कियत् सुन्दररीत्या केवलम् आवलेयः एव। पश्यतु केवलम् आवलेयाः। अनन्तरं पर्पटकं सर्वमत्र अस्ति। भोजनं व्यजनं किचडि रोटिका सर्वमस्ति अत्र। ये आगच्छन्ति तेषां हस्ते ते एकं ब्याण्ड् ददाति। तादृशानि ब्याण्ड् एव इत्युक्ते आगत्य यावत् बहु सम्यक् पद्धतिः एव। अतः एव अहं चित्रं स्वीकृतवान्। बहु सम्यक् पद्धतिः एव। सार्धत्रिशतं रूप्यकाणि यावत् शक्यं खादतु। किन्तु यदि भोजनम् अवशिष्टं भवति चेत् सार्धद्विशतं रूप्यकाणि अधिकं दातव्यम्। एतदेव पद्धतिः। धन्यवादः। प्रसादः अल्कापुरी वडोदरातः।